वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मुखं करोति वाचालं पङ्गुलङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुजुस्तव मामका पाण्डवाश्चैव किमकुर्वत सञ्जय वंशसि जिनानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नोऽस्मिन् यथा देहे कौमारं जवनं जरा तथा देहान्तरप्राप्ति धीरतत्र न मुह्यति नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक न चैनं क्लेदयन्त्यापो न शोषयति मारुता विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिता समदर्शिना अहं सर्वस्य प्रभवो मतः सर्वं प्रवर्तते इति मत्वा भजते मां बुधा भावसमन्विता मच्चित्ता मद्गतः प्राणा बुधयन्तः परस्परं कथयन्तश्च मन्नित्यं तुष्यन्ति च रमन्ति च तेषां सततायुक्तानां भजता प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थ अहमज्ञानजन्तमा नाशयाम्यात्मभावस्तो ज्ञानदीपेन भास्वता यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुच सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः ॐ देव शान्तिः अंतरिक्ष शान्तिः पृथिवी शान्तिः आप शान्तिः वनस्पते शान्तिः विश्वदेव शान्तिः औषधीय शान्तिः सर्वं शान्तिः शान्ति शान्तिः सा मां शान्तिरेधि ॐ शान्ति शान्ति शान्तिः कायेन वाचा मनसेन्द्रिये वा बुद्ध्यात्मना प्रकृते स्वभावात् करोमि यज्जत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि। सारा हमको ये स्टेज को आध्यात्मिक रूप से प्रेजेंट करिथिबारु बहुत ही धन्यवाद। आपन को छोटा सरप्राइज बहुत बहुत धन्यवाद सारा।